श्रीवेङ्कटेशसहस्रनामस्तोत्रम्। वेङ्कटेशो विरूपाक्षो विश्वेशो विश्वभावनः विश्वसृट्विश्वसंहर्ता विश्वप्राणो विराट्वपुः शेषाद्रिनिलयो शेष भक्तदुःखप्रणाशनः शेषस्तुत्यः शेषसायी विशेषज्ञो विभुस्वभूः विष्णुश्चिष्णुश्च वद्धिष्णु रुत्सहिष्णुः सहिष्णुकः भ्राजिष्णुश्च ग्रसिष्णुश्च वट्टिष्णुश्च भरिष्णुकः कालयन्ता कालगोप्ता कालान्तकोऽखिलः कालगम्य कालकण्ठ वन्द्यः कालकलेश्वरः शम्भुस्वयं भूरम्भोजनाभिस्तम्भितवारिधिः अम्भोधिनन्दिनी जानिः शोणाम्भोजपदप्रभः कम्बुग्रीव शम्बरारीरूप शम्बरजेक्षणः बिम्बाधरो बिम्बरूपी प्रतिबिम्बक्रियातिगः गुणवान् गुणगम्यश्च गुणातीतो गुणप्रियः दुर्गुणध्वंसकृत्सर्व सुगुणो गुणभासकः परेश परमात्मा च परं ज्योतिः परागतिः परं पदं वियद्वासाः पारम्पर्यशुभप्रदः ब्रह्माण्डगर्भो ब्रह्मण्यो ब्रह्मसृट्ब्रह्मबोधितः ब्रह्मस्तुत्यो ब्रह्मवादी ब्रह्मचर्यापरायणः सत्यव्रतार्थसन्तुष्टः सत्यरूपी झुषाङ्गवान् सोमकप्राणहारी च नीताम्नायोऽब्धिसञ्चरः देवासुरवरस्तुत्यः पतन्मन्दरधारकः धन्वन्तरि कच्छपाङ्गः पयोनिधि विमन्थकः अमरामृतसन्धाता धृतसम्मोहिनी वपुः हरमोहकमायावी रक्षःसन्दोहभञ्जनः हिरण्याक्षविदारी च यज्ञो यज्ञविभावनः यज्ञीयोर्विसमुद्धता लीलाक्रोडप्रतापवान् दण्डकासुरविध्वंसी वक्रदंष्ट्रक्षमाधरः गन्धर्वशापहरणः पुण्यगन्धो विचक्षणः करालवक्त्रः सोमार्क नेत्रषड्गुणवैभवः श्वेतघोणी घोडितभ्रूर्घुर्घुरध्वनिविभ्रमः द्राघेयान्नीलकेशी च जाग्रदम्बुजलोचनः घृणावान् घृणिसम्मोहो महाकालाग्निदीधितिः ज्वालाकराळवदनो महोल्काकुलवीक्षणः सटानिर्भिन्नमेघौघोदंष्ट्रारुत्व्याप्तदिक्तटः उच्छ्वासाकृष्णभूतेषु निःश्वासत्यक्तविश्वसृट् अन्तर्भ्रमज्जगद्गर्भोऽनन्तो ब्रह्मकपालहृत् उग्रो वीरो महाविष्णु ज्वलन सर्वतोमुखः नृसिंहो भीषणो भद्रो मृत्युः सनातनः सभास्तम्भोद्भवो भीम क्षीरोमाली महेश्वरः द्वादशादित्यचूडालः कल्पधूमसटाच्छविः हिरण्यकोरस्थलभिन्नकः सिंहमुखो नगः प्रह्लादवरदो धीमान् भक्तसङ्घप्रतिष्ठितः
ब्रह्मरुद्रादिसंसेव्यः सिद्धसाध्यप्रपूजितः लक्ष्मीनृसिंहो देवेशो ज्वालाजिह्वान्त्रमालिकः खड्गे खेटे महेश्वासी कपाली मुसलिहली पाशी शूली महाबाहो ज्वरघ्नो रोगलुण्ठकः मौञ्जीयुक्छात्रकोदण्डी कृष्णाजिनधरो वटुः अधीतवेदो वेदान्तोद्धारको ब्रह्मनैष्ठिकः अहीनशयनप्रीतः आदितेयो नघो हरिः संवित्प्रियः सामवेद्यो बलिवेश्म प्रतिष्ठितः बलिक्षालितपादाब्जो विन्ध्यावली विमानितः त्रिपादभूमिस्वीकर्ता विश्वरूपप्रदर्शकः धृतत्रिविक्रमः स्वाङ्घ्रे नखभिन्नाण्डखर्परः पश्चातावाहिनीधारा पवित्रेत जगत्त्रयः विधिसम्मानितः पुण्यो दैत्ययोद्धा जयोचितः सुरराज्यप्रदः शुक्र मदहृत्सुगतीश्वरः जामदग्न्यकुठारी च कार्तवीर्यविदारणः रेणुकाया शिरोहारी दुष्टक्षत्रियमर्दनः वच्चस्वी दानशीलश्च धनुष्मान् ब्रह्मवित्तमः अत्युदग्रः समग्रश्च न्यक्रोधो दुष्टनिग्रहः रविवंशः समुद्भूतो राघवो भरताग्रजः कौसल्यातनयो रामो विश्वामित्रप्रियङ्करः ताटकारि सुबाहुघ्नो बलातिबलमन्त्रवान् आहल्याशापविच्छेदी प्रविष्टजनकालयः स्वयंवरसभा संस्थ ईशचापप्रभञ्जनः जानकी परिणीता च जनकाधीशसंस्तुतः जमदग्नितनुजात योद्धा योध्याधिपाग्रणीः पितृवाक्यप्रतिपाल त्यक्तराज सलक्ष्मणः ससीतश्चित्रकूटस्थो भरताहितराज्यकः काकदर्पप्रहर्ता च दण्डकारण्यवासकः पञ्चवट्यां विहारी च स्वधर्मपरिपोषकः विराधः अगस्त्यमुख्य मुनिसम्मानितः पुमान् इन्द्रचापधरः खड्ग धरश्चाक्षयसायकः खरान्तको दूषणारे स्त्रिरस्करी पुरुषः ततः शूर्पणखानासा चेतावल्कलधारकः जटावान् पर्णशालास्थो मारीचबलमर्दकः पक्षिराट्कृतसंवादो रवितेजा महाबलः शबर्यानीतफलभो हनुमत्परितोषितः सुग्रीवाभयदो दैत्य कायक्षेपणभासुरः सप्ततालसमुच्छेत्ता वालिहृत्कपि संवृतः वायुसूनुकृतासेव त्यक्तपम्पकुशासनः उदन्वत्तीरगशूरो विभीषणवरप्रदः सेतुकृद्दैत्यः प्राप्त लङ्कोलङ्कारवान् स्वयम् अतिकाय शिरश्चेत्था कुम्भकर्णविभेदनः दशकण्ठशिरोध्वंसी जाम्बवत्प्रमुखावृतः जानकी
लक्ष्मीसरः केळिलोलो लक्ष्मीसोलोकरक्षकः देवकी गर्भसम्भूतो यशोदेक्षणलालितः वासुदेव कृतस्तोत्रो नन्दगोपमनोहरः चतुर्भुजः कोमलाङ्गो गदावान्नीलकुन्तलः पूतना प्राणसंहर्ता तृणावत्ता विनाशनः गर्गारोपितनामाङ्को वासुदेवो ह्यधोक्षजः गोपिकास्तन्यपायी च बलभद्रानुजोच्युतः वैयाघ्रनखभूषश्च वत्सजित्वत्सवर्धनः क्षीरसारासनरतो दधिभाण्डप्रमर्दनः नवनीतापहर्ता च नीलनीरदभासुरः आभीरदृष्टदौजन्यो नीलपद्मनिभाननः मातृदर्शितविश्वास्य उलूखलनिबन्धनः नलकोबरशापान्तो गोधूलिचुरिताङ्गकः गोसंघरक्षकश्रीशो बृन्दारण्यनिवासकः वत्सान्तको बकद्वेषी दैत्याम्बुदमहानिलः महाजगरचण्डाग्निः शकटप्राणकण्टकः इन्द्रसेव्यः पुण्यगात्रः खरजिच्चण्डदीधितिः तालपक्वफलासी च कालीयफणिदर्पः नागपत्नी स्तुते प्रीतः प्रलम्बासुरखण्डनः दावाग्निबलसंहारी फलाहारी गदाग्रजः गोपाङ्गनाचेलचोरः पाथो लीलाविशारदः वंशगानप्रवीणश्च गोपीहस्ताम्बुजाचितः मुनिपत्न्या हृताहारो मुनिश्रेष्ठो मुनिप्रियः गोवर्धनाद्रिसन्धत्ता संक्रन्दनतमोपहः सदुद्यानविलासी च रासक्रीडापरायणः वरुणाभ्यर्चितो गोपी प्रार्थितः पुरुषोत्तमः अक्रूरस्तुतिसम्प्रीतः कुब्जायौवनदायकः मुष्टिकोरप्रहारी च चाणूरोदरधारणः मल्लयुद्धाग्रगण्यश्च पितृबन्धनमोचकः मत्तमातङ्गपञ्चास्यः कंसग्रीवानिकृन्तनः उग्रसेनप्रतिष्ठाता रत्नसिंहासनस्थितः कालनेमीखलद्वेषी मुचुकुन्दवरप्रदः साल्वसेवितदोद्धर्ष राजस्मयनिवारणः रुक्मिगर्वापहारी च रुक्मिणीनयनोत्सवः प्रद्युम्नजनकः कामी प्रद्युम्नो द्वारकाधिपः मण्याहर्ता महामायो जाम्बवत्कृतसङ्गरः जाम्बूनदाम्बरधरो गम्यो जाम्बवती विभुः कालिन्दी प्रथिता राम केलिर्गुञ्जावतंसकः मन्दारसुमनोभास्वान् सचेशाभीष्टदायकः सत्राजिन्मानसोल्लासी सत्याजाने स्वभावः शतधन्वहरसिद्धः पाण्डवप्रियकोत्सवः भद्रप्रियः सुभद्राय भ्राता नाज्ञाजिति विभुः किरीटकुण्डलधरः कल्पपल्लवलालितः भैष्मीप्रण
भाषावान् मित्रविन्दाधिपो भयः स्वमूर्तिकेलिसम्प्रीतो लक्ष्मणोदारमानसः प्राग्ज्योतिषाधिपध्वंसी तत्सैन्यान्तकरो मृतः भूमिस्तुतो भूरिभोगो भूषणाम्बरसंयुतः बहुरामाकृताह्लादो गन्धमाल्यानुलेपनः नारदादृष्टचरितो देवेशो विश्वराट् गुरुः बाणबाहो विदारश्च तापज्वरविनाशकः उषोद्धर्षयिता व्यक्तः शिववाक्तोष्टमानसः महेशज्वरसंस्तुत्यः शीतज्वरभयान्तकः मृगराजोद्धारकश्च पौण्ड्रकादेवधूत्यतः विविधारिच्छलोद्विग्न ब्राह्मणेषु दयापरः जरासन्धबलद्वेषी केशिदैत्यभयङ्करः चक्रे चैत्यान्तकः सभ्यो राजबन्धविमोचकः राजसूयः वीर्भोक्ता स्निग्धाङ्गशुभलक्षणः धानाभक्षणसम्प्रीतः कुचेलाभीष्टदायकः सत्त्वादिगुणगम्भीरो द्रौपदीमानरक्षकः भीष्मध्येयो भक्तवश्यो भीमपूज्यो दयानिधिः दन्तवक्त्रशिरश्चेत्ता कृष्ण सखस्वराट् वैजयन्ती प्रमोदे च बर्हि बर्ह विभूषणः पार्थकौरवसन्धान कारी दुःशासनान्तकः बुद्धो विशुद्धः सर्वज्ञ क्रतुहिंसा विनिन्दकः त्रिपुरस्त्रीमानभङ्गः सर्वशास्त्रविशारदः निर्विकारो निर्ममश्च निराभासो निरामयः जगन्मोहकधर्मे च दिग्वस्त्रो दिक्पतीश्वरः कल्के म्लेच्छप्रहत्ता च दुष्टनिग्रहकारकः धर्मप्रतिष्ठाकारी च चातुर्वर्ण्यविभागकृत् युगान्तको युगाक्रान्तो युगकृत्युगभासकः कामारि कामकारी च निष्काम कामितार्थदः भर्गो वरेण्यः सवितुः साङ्घ्ये वैकुण्ठमन्दिरः हयग्रीव कैटभारि ग्राहग्नो गजरक्षकः सर्वसंशयविच्छेत्ता सर्वभक्तसमुत्सुकः कपर्दिकामहारी च कलाकाष्ठास्मृतिधृतिः अनादिरप्रमेयौजाः प्रधानः सन्निरूपकः निर्लेपो निःस्पृहो सङ्गो निर्भयो नीतिपारगः निष्प्रेष्यो निष्क्रियः शान्तो निष्प्रपञ्चो निधिर्णयः कर्म्यकर्मी विकर्मी च कर्मेप्सु कर्मभावनः कर्माङ्गकर्मविन्यासो महाकर्मी महाव्रती कर्मभुक्कर्मफलदः कर्मेशः कर्मनिग्रहः नरो नारायणो दान्तः कपिलः कामदः शुचिः तप्ता जप्ता क्षमालावान् गन्तानेतालयो गतिः शिष्टो द्रष्टा रिपुद्वेष्टा रोष्टावेष्टा महानटः रोद्धा बोद्धा महायोद्धा श्रद्धावान् सत्यधिशुभः मन्त्री मन्त्रो मन्त्रगम्यो मन्त्रकृत् परमन्त्रहृत् मन्त्रभृन्मन्त्रफलद
स्थिरप्रज्ञस्थिरासनः स्थिरयोगस्थिराधारः स्थिरमार्गस्थिरागमः निःश्रेयसो निरीहोऽग्नि निरवत्यो निरञ्जनः निर्वैरो निरहङ्कारो निर्दम्भो निरसूयकः अनन्तोऽनन्तबाहुरुरनन्ताङ्घ्रिरनन्तदृक् अनन्तवक्त्रोऽनन्ताङ्गो नन्तरूपो ह्यनन्तकृत् ऊर्ध्वरेता ऊर्ध्वलिङ्गो यूध्वमूर्ध्वोऽध्वशाखकः ऊर्ध्वोऽध्वाध्वरक्षी च यूध्वज्वालो निराकुलः बीजं बीजप्रदो नित्यो निदानं निष्कृतिकृति महानणीयन् गरिमा सुषमा चित्रमालिकः नभस्सृन्नभसो ज्योतिर्नभस्वान्निर्नभानभः अभुर्विभो प्रभुः शम्भुर्महीयान्भुर्भुवाकृतिः महानन्दो महाशौरो महोरासेर्महोत्सवः महाक्रोधो महाज्वालो महाशान्तो महागुणः सत्यव्रतः सत्यपरः सत्यसन्धः सतां गतिः सत्येशः सत्यसङ्कल्पः सत्यचारित्रलक्षणः अन्तश्चरो ह्यन्तरात्मा परमात्मा चिदात्मकः रोचनो रोचमानश्च साक्षी सौरिजनार्दनः मुकुन्दो नन्दनिष्पन्दः स्वर्णबिन्दुः पुरन्दरः अरिन्दमः सुमन्दश्च कुन्दमन्दारहासवान् स्यन्दनारूढचण्डाङ्गो ह्यानन्दीनन्दनन्दनः अनसूयानन्दनोत्री नेत्रानन्दः सुनन्दवान् शङ्खवान् पङ्कजकरः कुङ्कुमाङ्को जयाङ्कुशः अम्भोजमकरन्दाढ्यो निष्पङ्को गरुपङ्किलः इन्द्रश्चन्द्ररथश्चन्द्रोऽतिचन्द्रश्चन्द्रभासकः उपेन्द्र इन्द्रराजश्च वागीन्द्रश्चन्द्रलोचनः प्रत्यक्पराक्परं धाम परमार्थः परात्परः अपारवाक् पारगामी पारावारः परावरः सहस्वानर्थदाता च सहनः साहसी जयी तेजस्वी वायुविशिखी तपस्वी तापसोत्तमः ऐश्वर्योद्भूतिकृद्भूतिरैश्वर्याङ्गकलापवान् अम्भोदिशायी भगवान् सर्वज्ञः सामपारगः महायोगी महाधीरो महाभोगी महाप्रभुः महावीर
क्षेत्र प्रियक्षेमकरो मरुत् भक्तिप्रदो मुक्तिदायी शक्तिदो युक्तिदायकः शक्तियुङ्मुक्तिकस्रग्वी सूक्तिराम्नाय सूक्तिगः धनञ्जयो धनाध्यक्षो धनिको धनदाधिपः महाधनो महामानी दुर्योधनविमानितः रत्नाकरो रत्नरोचि रत्नगर्भाश्रयः शुचिः रत्नसानो निधिर्मौळि रत्नभारत्नकङ्कणः अन्तर्लक्ष्योत्तरभ्यासी चान्तध्येयोजितासनः अन्तरङ्गोदयावांश्च यन्तर्मायो महार्णवः सरसः सिद्धरसिकः सिद्धिः साध्यः सदा गतिः आयुप्रदो महायुष्मानच्चिष्मानोषधीपतिः अष्टश्रीरष्टभागोष्टककुव्याप्तयशोव्रती अष्टापदः सुवर्णाभो यष्टमूर्तिस्त्रिमूर्तिमान् अस्वप्नस्वप्नगस्वप्नः सुस्वप्नफलदायकः दुःस्वप्नध्वंसको ध्वस्तदुर्निमित्तः शिवङ्करः सुवर्णवर्णः सम्भाव्यो वर्णितो वर्णसम्मुखः सुवर्णमुखरीतिरशिवध्यातपदाम्बुजः दाक्षायणीव च स्तुष्टो दुर्वासो दृष्टिगोचरः अम्बरीषव्रतप्रीतो महाकृत्ते विभञ्जनः महाभिचारकध्वंसी कालसर्पभयान्तकः सुदर्शनः कालमेघश्यामः श्रीमन्त्रभावितः हेमाम्बुजसरस्नायी श्रीमनोभाविताकृतिः श्रीपदत्ताम्बुजस्रग्वी श्रीकेळि श्रीनिधिर्भवः श्रीप्रदो वामनो लक्ष्मी नायकश्च चतुर्भुजः सन्तृप्तस्तर्पितस्तीर्थस्नातृसौख्यप्रदर्शकः अगस्त्यस्तुतिसंहृष्टो दर्शिताव्यक्तभावनः कपिलाचिः कपिलवान् सुस्नाताघविपाटनः वृषाकपिः कपिस्वामी मनोन्तस्थितविग्रहः वह्निप्रियोत्थसम्भाव्यो जनलोकविधायकः वह्निप्रभो वह्नितेज शुभाभीष्टप्रदोऽयमी वारुणक्षेत्रनिलयो वरुणो वारणाचितः वायुस्थानकृतावासो वायुगो वायुसंभृतः यमान्तकोऽभिजननो यमलोकनिवारणः यमिनामग्रगण्यश्च संयमी यमभावितः इन्द्रोद्यानसमीपस्थः इन्द्रदृग्विषयप्रभुः यक्षराट्सरसेवासो यक्षय्यानिधिकोशकृत् स्वामितीर्थकृतावासः स्वामिध्येयो ह्यधोक्षजः वराहाद्यष्टतीर्थाभिः सेविताङ्घ्रि सरोरुहः पाण्डुतीर्थाभिषिक्ताङ्गो युधिष्ठिरवरप्रदः भीमान्तःकरणारूढः श्वेतवाहनसख्यवान् नकुलाभयदो मात्रे सहदेवाभिवन्दितः कृष्णसपथसन्धात कुन्तीस्तुतिरतोदमी नारदादिमुनिस्तुत्यो नित्यकर्मापरायणः दर्शिताव्यक्तरूपश्च
जनचित्ततमोपहः मत्स्यवामनकूर्मादि तीर्थराजः पुराणभृत् चक्रध्येयपदाम्भोजः शङ्खपूजितपादुकः रामतीर्थविहारी च बलभद्रप्रतिष्ठितः जामदग्न्यः सरस्तीर्थ जलसेचनतर्पितः पापापहारिकीलाल सुस्नाताघविनाशनः नभो गङ्गाभिषिक्तश्च नागतीर्थाभिषेकवान् कुमारधारातीर्थस्थो वटुवेष सुमेखलः वृद्धस्य सुकुमारत्व प्रदः सौन्दर्यवान् सुखे प्रियं वदो महाकुक्षीरिक्ष्वाकुकुलनन्दनः नीलगोक्षीरधाराभूर्वराहाचलनायकः भरद्वाजप्रतिष्ठावान् बृहस्पतिविभावितः अञ्जनाकृतपूजावान् आञ्जनेयाकराचितः अञ्जनाद्रिनिवासश्च मुञ्जकेशपुरन्दरः किन्नरद्वयसम्बन्धी बन्धमोक्षप्रदायकः वैखानसमखारम्भो वृषज्ञेयो वृषाचलः वृषकाय प्रभेत्ता च क्रीडनाचारसम्भ्रमः संवत्सलेयविन्यस्त राज्यो नारायणप्रियः दुर्मेधो भञ्जक प्राज्ञो ब्रह्मोत्सवमहोत्सुकः भद्रासुरशिरश्छेत्ता भद्रक्षेत्री सुभद्रवान् मृगयाक्षीणसन्नाः शङ्खराजन्यतुष्टितः स्थाणुस्थो वैनतेयाङ्ग भावितो ह्यशरीरवान् भोगीन्द्रभोगसंस्थानो ब्रह्मादिगणसेवितः सहस्रार्कच्छटाभास्व विमानान्तस्थितो गुणी विश्वक्सेनकृतस्तोत्रः सनन्दनवरीवृतः
नमस्तो